श्री चिंतामणि पार्श्वनाथ स्तोत्रम शार्दुल विक्रीडितम वृत्तम में सुनिए। कर्पूरमयं सुधारसमयं किं चन्द्ररोचिर्मयं किं लावण्यमयं महामणिमयं कारुण्यकेलीमयं विश्वानन्दमयं महोदयमयं शोभामयं चिन्मयं शुक्लध्यानमयं वपुर्जिनपतेर्भूयाद्भवालम्बनम्। पातालं कलयन् धरान्धवलयन् आकाशमापूरयन् दिक्चक्रं क्रमयं सुरासुरनर श्रेणीं च विस्मापयन् ब्रह्माण्डं सुखयन् जलानि जलधे फेनच्छलालोलयन् श्रीचिन्तामणि पार्श्वसम्भवयशो हंसश्चिरं राजते। पुण्यानां विपणिस्तमोदिनमणिः कामे भुकुम्भे सृणीर्मोक्षे निःसरणिः सुरेन्द्रकरिणी ज्योतिप्रकाशारिणिः दाने देवमणिर्नतोत्तमजन श्रेणिः कृपासारिणी विश्वानन्दसुधा घृणिर्भवभिदे श्रीपार्श्वचिन्तामणिः। श्रीचिन्तामणि पार्श्वविश्वजनता सञ्जीवनस्त्वं मया द्रष्टस्तात ततः श्रियः समभवन् नाशक्रमाचक्रिणम् मुक्तिः क्रीडति हस्तयोर्बहुविधं सिद्धं मनोवाञ्छितं दुर्दैवं दुरितं च दुर्दिनभयं कष्टं प्रणष्टं मम। यस्य प्रौढतमप्रतापतपनः प्रोद्दामधामा जङ्घालः कलिकालकेलिदलनो मोहान्धविध्वंसकः नित्योद्योतपदं समस्तकमला केलिग्रहं राजते स श्रीपार्श्वजिनो जने हितकर चिन्तामणिः पातु माम्। विश्वव्यापितमोहिनस्तितरणीर्बालोऽपि कल्पाङ्कुरो दारिद्राणि गजावलिं हरिशिशुः काष्ठान्निवह्ने कणः पीयूषस्य लवोऽपि रोगनिवहं यद्वत्तथा ते विभो मूर्तिः स्फूर्तिमति सति त्रिजगति कष्टान्निहर्तुं क्षमा।
चिन्तामणिमन्त्रमों कृतियुतं ह्रीङ्कारसाराश्रितं श्रीमर्हं नमियूणपाशकलितं त्रैलोक्यवशावहम् द्वेधा भूतविशापहं विषहरं श्रेयः प्रभावाश्रयम् सोल्लासं वसुहाङ्कितं जिनपुलिङ्गानन्ददं देहिनाम् ह्रीं श्रीं कारवरं नमोऽक्षरपरं ध्यायन्ति ये योगिनो हृत्पद्मे विनिवेश्य पार्श्वमधिपं चिन्तामणि संज्ञकम् भाले वामभुजे च नाभिकरयोर्भूयोर्भुजे दक्षिणे पश्चादष्टदलेषु ते शिवपदं द्वित्रैर्भवैर्यान्तहो शोका न कलह कलना नारीमारी प्रचारा नैवाधिर्न समाधिर्न च दरदुरिते दुष्टदारिद्रतानो नो शाकिन्यो ग्रहानो न हरिकरिगणा व्यालवैतालजाला जायन्ते पार्श्वचिन्ता मणिनतिवशतः प्राणिनां भक्तिभाजाम् गीर्वाणद्रुमधेनुकुम्भमणयस्तस्याङ्गणे रङ्गिणो देवादानवमानवः सविनयम् तस्मै हितध्यायिनः लक्ष्मीस्तस्य वशावशेव गुणिना ब्रह्माण्डसंस्थायिनी श्रीचिन्तामणि पार्श्वनाथमनिशं संस्तौति यो ध्यायति इति जिनपति पार्श्वः पार्श्वाख्ययक्षः प्रदलितदुरितौघः प्रीणितप्राणिसार्थः त्रिभुवनजनवाञ्छा दानचिन्तामणिकः शिवपदतरुबीजं बोधिबीजं ददातु शिवपदतरुबीजं बोधिबीजं ददातु शिवपदतरुबीजं बोधिबीजं ददातु।